चक्रमे विष्णुर्विष्णुश्चक्रमे चक्रमे विष्णुर्गोपा गोपा विष्णुश्चक्रमे चक्रमे विष्णुर्गोपाः विष्णुर्गोपा गोपा विष्णुर्विष्णुर्गोपा अदाभ्योदा आभ्यो गोपा विष्णुर्विष्णुर्गोपा अदा आभ्यः गोपा अदाभ्योदा आभ्यो गोपा गोपा अदा आभ्यः अदा आभ्य इत्यदा आभ्यः न तो रभयं न च सर्पभयं न च व्याघ्रभयं न च मृत्युभयम् यस्यापमृत्युर्न च मृत्युश्चरवं लभते सर्वं जयते इदं विश्वं भवदं विदाता बहोः कर्तारं यः यक्षे होतः अश्वः भूतेन सञ्जाः सभक्त इति संरक्तः उपेति देवान् प्रदुषीस्तुदोषः पाशः एकोपधस्पतिः देवलोकमिति देवान् लोकं प्रजानन्दचित्प्राजानन्द अग्निना हव्या स्वधितानि भक्षतो प्रजापतेरिति प्रजापतेः तपसा पापुर्धानः सत्यः जातः नदिभेः दिक्तं लक्ष्मेः स्वाहा कृतेन स्वाहा कृतेन हविषा स्वरोधा इति पुनः गाः याहि साध्या अभिः अदन्तो देवाः यस्देवानान्द्रियायुषं तन्मे अस्तत्रयायुषम् येन धाता बृहस्पतिरिन्द्रस्य जायुषे तावत् तेन देवरामिब्रह्मणा जीवादादेवानाय दीर्घायुत्वाय वर्चते दीर्घायुत्वाय बलाय वर्चते सुप्रजास्वाया जाता अथो देव शरदशतम् अहर्वा अश्वम्बरस्तान् महिमान् बजाजत तस्य पूर्वे समुद्रे योनिरेतो वा अश्वं महिमानावभृतः सम्बभोपतरहयो भूत्वा देवानवहत्वादि गन्धर्वानर्वासुरानश्वो मनुष्यान् समुद्र एवास्य बन्धः समुद्रो योनिः ॐ धनगणगौस्वाहन पुत्रपौत्रा राजेन्द्रार्कं वंशाभिवृद्धिरस्तु गोत्राभिवृद्धिरस्तु राजमुखे राजद्वारे सर्वदा दिग्विजय सिद्धिरस्तु शीघ्रमेव पुनर्दर्शन प्राप्तिरस्तु आप